Suresh uncle. ॐ दानस्तवधानामि सर्वभूतानां ब्रह्मादिपतिर्ब्रह्मणोऽधिपतिः शिवो मे हस्तु। लोकेत्वा वाजवस्थो वाजवस्थ देवोपसविता प्राप्तश्रेष्ठतमा जगर्मणे जनानो हस्तिदादे यहुदास्य बर्हिते तन्नो देवीर्भक्षगावो भवन्तु वीरते यो भिक्षवन्तु नः। परमेकाक्षरं ब्रह्माविद्याव्यक्तं सनातनम्। प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महुमहिताः गोब्राह्मणेभ्यः सुमस्नित्यं लोकाः समस्ता सुखिनो भवन्तु। अस्तु। पृथिवी सस्यमालिनी देशोऽयं शोभरितः शूद्राः महाभ्यो नमः। मन्त्रात्ता सत्या सबला सन्तति भवन्तो महान्तो मणिगृह्णन्तोऽस्य देवदेवस्य महादेवस्य अखिलाण्डकोटि ब्रह्माण्डनायकस्य अखिलाण्डेश्वरम्बिकापदेः जलकण्ठेश्वर स्वामिनः अनुष्ठीयमाने शुक्ल प्रदोष दिन विशेष सायन्तनीय विशेष मण्डपालङ्कारे नन्दिकेश्वर स्वामिनः विशेष प्रदोषनायक मूर्तिनः महाभिषेके मन्त्रतन्त्र क्रियालोपे कालनेपे श्रद्धालोपे सत्यपि सर्वं यथा शास्त्रानुष्ठितं भूया श्रुति भवन्तो महान्तो अनुगृह्णन्तु। उभयकर्तॄणां सर्वेषां जलकण्ठेश्वरालय निर्वाहकर्तॄणां प्रदोष उभय कैङ्कर्यपराणां भक्तमहाजनानां क्षेमस्थैर्ये जैव्ये वीर्ये विजये आयुः आरोग्य भूयो श्रुति भवन्तो महान्तो अनुगृह्णन्तु। सर्वे जना सुखिनो भवन्तु, समस्त सन्मङ्गलानि सन्तु। अयं धर्मः उत्तरोत्तरम् अभिवृद्धोऽस्तु, देशोऽयं निर्वत्रमोऽस्तु। सर्वं श्री प्रदोषनायकमूर्तिनः नन्दिकेश्वरमूर्तिनः दिव्य कमलपादार्पितम्। तथैवास्तु। ॐ पुष्पं वेद पुष्पवान् प्रजावान् पशवान् भवति। तां पुष्पं पुष्पवान् प्रजावान् पशवान् भवति। एवं वेद लोपामायतनं वेद आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति। आयतनवान् भवति। सपर्णवामायतनम् आयतनवान् भवति। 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 लोकोक्षरागं प्रतिष्ठितां वेद राजाधिराधाय पृथक्। कामान् कामकामान्। कामेश्वरो वै श्रवणो ददातु। राजवै श्रवणाय। महाराजाय नमः। यक्षसुन्दरसुव्रतमः कल्याणो द्रोणागितः पार्हीवरप्रकारेण सभेन गतामहे। सभेन गतमानाः अक्रूरेणेव सर्पिताः। सर्वा इन्द्रेण वृजनास्य यजामसि। यस्याजवृतभो हविः। पुरुषाय विद्महे वक्रतुण्डाय तन्नो तन्ति प्रचोदयात्। पुरुषाय विद्महे महासेनाय तन्नः षण्मुखः प्रचोदयात्। धीमहि विद्महे महादेवाय तन्नो धीमहि। रुद्रः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे चक्रतुण्डाय तन्नो धीमहि। नन्दी प्रचोदयात्। नमः प्रदोषाय मूर्तेन वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। कैलासशैलधवलाङ्गविरोधमानं श्रोतोपवीतशतसामरभूषणाढ्यं वन्दे ललामकलितं शिवयोगयोग्यं कुण्ठेन्धं सद्फलवन्ति केशम्। ॐ हां नन्दिकेश्वराय नमः। ॐ हां व्योमव्यापिने नमः। ॐ हां व्योमरूपाय नमः। ॐ हां सर्वव्यापिने नमः। ॐ हां शिवाय नमः। ॐ हां आनन्दाय नमः। ॐ हां अनादाय नमः। ॐ हां अनाश्रिताय नमः। ॐ हां ध्रुवाय नमः। ॐ हां शाश्वताय नमः। ॐ हां योगपीठसंस्थिताय नमः। ॐ हां नित्यं योगिने नमः। ॐ हां ध्यानाहाराय नमः। ॐ हां ॐ नमः शिवाय नमः। ॐ हां सर्वप्रभुवे नमः। ॐ हां शिवाय नमः। ॐ हां सर्वाय नमः। ॐ हां व्योमव्यापिने नमः। ॐ हां ईशानमुक्ताय नमः। ॐ हां तत्पुरुषवक्त्राय नमः। ॐ हां महोरयाय नमः। ॐ हां। సత్యోజాతమూర్తియే నమః ఓం నమో నమః ఓం గుహ్యాదిత్యాయ నమః ఓం గోత్రే నమః ఓం నిధనాయ నమః ఓం అనిధనాయ నమః ఓం సర్వయోగాదిగతాయ నమః ఓం జ్యోతిరూపాయ నమః ఓం పరమేశ్వరపరాయ నమః ఓం అచేతన అచేతనే నమః ఓం వ్యోమిన్ వ్యోమిన్ నమః ఓం వ్యాపిన్ వ్యాపిన్ నమః ఓం అరూపిణ్ నమః ఓం ప్రథమ ప్రథమ నమః ఓం తేజ తేజః నమః ఓం జ్యోతిర్జ్యోతిః నమః ఓం అరూపే నమః ఓం అగ్నే నమః ఓం ధూమే నమః ఓం అస్మే నమః ఓం నాదే నమః ఓం నానా నానా నమః ఓం దూదు దూదు నమః ఓం భూహు నమః ఓం భువః నమః ఓం శివః నమః ఓం నిధన నమః ఓం నిధనోద్భవ నమః ఓం సర్వభూత సుఖప్రద నమః ఓం సర్వసాన్నిధ్యకర నమః ఓం బ్రహ్మ విష్ణు రుద్రమ నమః ఓం అనర్చిత అనర్చిత నమః ఓం అసంస్కృత అసంస్కృత నమః ఓం పూర్వస్థిత పూర్వస్థిత నమః ఓం దురు నమః ఓం పరంగ పరంగ నమః ఓం లింగ లింగ నమః ఓం శబ్ద శుద్ధ నమః ఓం సూక్ష్మ సూక్ష్మ నమః ఓం శివ నమః ఓం సర్వ నమః ఓం సర్వద నమః ఓం నమో నమః శ్రీ జలకంఠేశ్వర శివాయ నమః ప్రదోషనాయ మూర్తి నమః నందికేశ్వరాయ నమః నామార్చన పత్ర బిల్వార్చన పూజాన్ సమర్పయామి. దావిద స్తోత్రం వదారయ. இடரினும் தளரினும் எனதொரு நோய் தொடரினும் உனகழல் தொழுதெழுவேன். கடல் தனில் அமுதொடு கலந்த நஞ்சை மிடறினில் அடக்கிய வேதியனே, இதுவோ எமை ஆளுமாறு ஈவதொன்றெமக்கில்லையே, அதுவோ உனதின் அருளாவடுதுறை அரணே. காலம் உண்டாவதை பாதம் செய்து உய்மி கருதறிய ஞானம் உண்டானோடும் நான்முகன் வானவர் நன்னறிய ஆலம் உண்டான் எங்கள் பாண்டிபிரான் தன்னடியவர்க்கு மூல பண்டாரம் வழங்குகின்றான் வந்து முன்னிலே. கற்றவர் விழுங்கும் கற்பக கனியை, கரையிலா கருணை மா கடலை, மற்றவரறியா மாணிக்கமலையை, மதிப்பவர் மடமணி விளக்கை, செற்றவர் புறங்கள் செற்றையும் சிவனை, திருவீழிமிழலை வீற்றிருந்த கொற்றவன் தன்னை கண்டு கண்டுள்ளம் குளிரையின் கண் குளிர்ந்தனவே. குழலொலி கூத்தொலி எத்தொலி எங்கும் குழாம் பெருகி விழவொளி விண்ணளவும் சென்று வெம்மை மிகு திருவாரூரில் மழவிடையார்க்கு வெளி வெளியானாய் மனம் செய்குடி பிறந்த பழ அடியாரோடும் கூடி எம்மானுக்கே பல்லாண்டு கூறுதுமே. ஆலமே அமுதமாக உண்டு வானவர் கழித்து காரணை மார்கண்டற்காக காந்தனை அடியேற்கு இன்று ஞாலம் நின் புகழே ஆக வேண்டும் நான் மறைகளேத்தும் சீலமே ஆலவாயில் சிவபெருமானே என்றார். வந்து இறையடியில் தாமும் வானவர் மகுடகோடி வந்தியின் மணிகள் சிந்த வேந்திரப் படையார் தாக்கி அந்தியும் பகலும் தொண்டர் அழகிடும் குப்பையாக்கும் நந்தியம் பெருமான் பாத நகை மலர் முடிமேல் வைப்பாம். வான்முகில் வளாது பெய்க, மலிவளம் சுரக்க, மன்னன் பொன்முறையரசு செய்க, குறைவிலாதுயிர்கள் வாழ்க, நான் மறை அறங்கள் ஓங்குக, நற்றவம் வேள்வி மல்க, மேன்மை கொள் சைவ நீதி விளங்குக உலகமெல்லாம், மேன்மை கொள் சைவ நீதி விளங்குக உலகமெல்லாம், மேன்மை கொள் சைவ நீதி விளங்குக உலகமெல்லாம். ஹர ஹர நம பார்வதி பதையே. ஹர ஹர மகாதேவ. ఓం ఆప్యో మాతో మే నిగదతే దేవసుపానేతాని ఏతావంతో మే దేవానాం సవాః ఏవాస్మై సవాన్ ప్రయచ్చन्ति సయేనం పునఃస్వంతే రాజాయ దేవసో రాజా భవతి రాజాధిరాజాయ అమోఘవదన్వై సదనాది కుర్మహే తమే కామాన్ కామకామాధిపత్యం స్వామి సుదో సమనోదాయో వేదాయ మహారాజాయ నమః. सब अपना सबके तरफ नहीं रहता। आँय? ना।